शनैश्चरकृत श्रीनृसिंहस्तुति। श्रीकृष्ण उवाच सुलभो भक्तियुक्तानां दुर्दर्शो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः। शनैश्चरस्तत्र नृसिंहदेवा स्तुतिं चकारामलचित्तवृत्तिः। प्रणम्य साष्टाङ्गमशेषलोक किरीटनीराजितपादपद्मम्। श्रीशनिरुवाच यत्पादपङ्कजरजः परमादरेण संसेवितं सकलकल्मषराशिनाशं कल्याणकारकमशेषनिजानुगानां सत्वं नृसिंहमयि देहि कृपावलोकम्। सर्वत्र चञ्चलतया स्थितया हि लक्ष्या ब्रह्मादिवन्द्यपदया स्थिरयान्यसेवी पादारविन्दयुगलं परमादरेण सत्वं नृसिंहमयि देहि कृपावलोकम्। यद्रूपमागमशिरः प्रतिपाद्यमाद्यम् आध्यात्मिकादिपरितापहरं विचिन्त्यं योगीश्वरैरपगताखिलदोषसङ्ख्यैः सत्वं नृसिंहमयि देहि कृपावलोकम्। प्रह्लादभक्तवचसा हरिराविरासीत् स्तम्भे हिरण्यकशिपुं य उदारभावः ऊर्वो निधाय उदरं नखरैर्दधार सत्वं नृसिंहमयि देहि कृपावलोकम्। यो नैजभक्तमनलाम्बुधिभूधरोग्रशृङ्गप्रपात विशदन्तसरीसृपेभ्यः सर्वात्मका परमकारुणिकोररक्ष सत्वं नृसिंहमयि देहि कृपावलोकम्। यन्निर्विकारपररूपविचिन्तनेन योगीश्वरा विषयवीतसमस्तरागा विश्रान्तिमापूरविनाशवतीं पराख्यां सत्वं नृसिंहमयि देहि कृपावलोकम्। यद्रूपमुग्रमरिमर्दनभावशाली सञ्चिन्तनेन सकला भवभीतिहारी भूतज्वरग्रहसमुद्भवभीतिनाशं सत्वं नृसिंहमयि देहि कृपावलोकम्। यस्योत्तमं यश उमापतिमग्रजन्म शक्रादिदैवतसभासु समस्तगीतं श्रुत्वैकः सर्वकमलप्रशमेकदक्षं सत्वं नृसिंहमयि देहि कृपावलोकम्। श्रीकृष्ण उवाच इत्थं श्रुत्वा स्तुतिं देवः शनिना कल्पितां हरिः उवाच ब्रह्मवृन्दस्तं शनिं तभक्तवत्सलः। श्रीनृसिंह उवाच प्रसन्नोऽहं शने तुभ्यं वरं वरय शोभनं यं वाञ्छसि तमेव त्वं सर्वलोकहितावहम्। श्रीशनिरुवाच नृसिंहत्वं मयि कृपां कुरु देवदयानिधे मद्वासरस्तव प्रीतिकरः स्याद्देवतापते। मत्कृतं तत्परं स्तोत्रं शृण्वन्ति च पठन्ति च सर्वान् कामान् पुरायेतः तेषां त्वं लोकभावनः। श्रीनृसिंह उवाच तथैवास्तु शनेऽहं वैरक्षो भुवनसंस्थितः भक्तकामान् पुरायिष्ये त्वं ममैकं वचः शृणु। त्वत्कृतं मत्परं स्तोत्रं यः पठेत् शृणुयाश्चयः द्वादशाष्टमजन्मस्थात् त्वद्भयं मास्तु तस्य वै। शनिर्नरहरिं देवं तथेति प्रत्युवाचः ततः परमसन्तुष्टो जयेति मुनयो वदन्। श्रीकृष्ण उवाच इदं शनैश्चरस्याथ नृसिंहदेव संवादमेतत्स्तवनं च मानवः शृणोति यः श्रावयते च भक्त्या सर्वाण्यभीष्टानि च विन्दते ध्रुवम्। इति श्रीभविष्योत्तरपुराणे
श्रीशनैश्चरकृत श्रीनृसिंहस्तुतिः।